ॐ श्री अनगादेवी अष्टोत्तरशतनामावली ॐ श्री अनगायै नमः ॐ महादेव्यै नमः ॐ महालक्ष्म्यै नमः ॐ अनगास्वामिपत्न्यै नमः ॐ योगीशायै नमः ं त्रिविदाघविदारिन्यै नमः ॐ त्रिगुणाय नमः वं अष्टपुत्रकुटुम्बिन्यै नमः वं सिद्धसेव्यपदे नमः ॐ आत्रेयगृहदीप्तायै नमः ॐ विनीतायै नमः वं अनसूयात्रिप्रीतिदायिन्यै नमः ज्ञायै नमः वों योगशक्तिस्वरूपिण्यै नमः योगातीतहृदे योगातीतहृदय भतृशुश्रोषनोत्कर्याय नमः वों मतिमच्चै नमः वों तापसि नमः ं तापत्रयप्रदे नमः ॐ चित्रासनोपविष्टायै नमः ॐ पद्मासनयुजे नमः वं रत्नाङ्गुलीयकलसत्पादाङ्गुल्यै नमः ॐ पद्मगर्भसमानाङ्ग्रितलायै नमः ॐ हरिद्राञ्चत्प्रदायै नमः ॐ मञ्जीरकलजत्रवे नमः ॐ शुचिवल्कलदारिण्यै नमः ॐ काञ्चीदामयुजे नमः ॐ गले माङ्गल्यसूत्रायै नमः ॐ ग्रैवेयालिद्रुते नमः ॐ क्वनत्कङ्कणयुक्तायै नमः ॐ पुष्पालङ्कृतये नमः ॐ अभीतिमुद्रहस्तायै नमः ॐ लीलाम्बोजदृते नमः ॐ ताटङ्कयुगलीदीप्तायै नमः ॐ नानारत्नसुदीप्तये नमः ॐ जानस्थिरात्र्यै नमः ं पालाञ्चत्तिलकायै तिलकायै नमः वों मालये नमः वों भर्तृराज्ञपालनाय नमः वों नानावेशद्रुते नमः वो पञ्चपर्वानितायै नमः वों विजरूपिकायै नमः ॐ सर्वावरणशीलायै नमः ॐ स्वबलावृतवेदसे नमः ॐ विष्णुपत्न्यै नमः ॐ वेदमात्रे नमः ॐ स्वच्छशङ्कध्रुते नमः ॐ मन्दहासमनोघ्नायै नमः ॐ मन्त्रतत्त्वविदे नमः दत्तपार्श्वनिवासाय नमः वों शक्तिस्थितायै नमः वं सद्रत्नवस्त्रदायै नमः वों मुखनिस्तृतसुपादत्रयी देव्यै नमः ॐ सर्वान्तगतये नमः वों गुह्यस्थानस्थितायै नमः ॐ पत्नीदायै नमः ॐ क्रोडस्थायै नमः ॐ पुत्रदायै नमः ॐ वंशवृद्धिकृते नमः ॐ हृद्गतायै नमः ॐ सर्वकामपूरणाय नमः ॐ कण्ठस्थितायै नमः ॐ हारादिभूषणदात्र्यै नमः ॐ प्रवासिबन्धुसंयोगदायिकायै नमः ॐ इष्टान्नदायै नमः ॐ वाक्शक्तिदायै नमः ॐ ब्राह्म्यै नमः ॐ आज्ञाबलप्रदात्र्यै नमः ॐ सदैश्वर्यकृते मुखस्थितायै नमः ॐ कविताशक्तिदाय नमः ॐ शिरोगतायै नमः ॐ ॐ नमः ॐ रौद्र्यै नमः ॐ जम्बासुरविद्याहिन्यै नमः ॐ जम्बवंशृते नमः ॐ दत्ताङ्कसंस्थिताय नमः ॐ वैष्णव्यै नमः ॐ इन्द्रराज्यप्रदायिन्यै नमः ॐ देवप्रीतिकृते नमः ॐ नहुषात्मजदात्र्यै नमः ॐ लोकमात्रे नमः ॐ धर्मकीर्तिसुबोधिन्यै नमः ॐ शास्त्रमात्रे नमः ॐ भार्गवक्षिप्रतुष्टायै नमः ॐ कालत्रयविदे नमः ॐ कार्तवीर्यव्रतप्रीतमतये नमः ॐ सुचये नमः ॐ कार्तवीर्यप्रसन्नायै नमः ॐ सर्वसिद्धिकृते नमः